श्रीसौलभ्यचूडामणिस्तोत्रम्। ब्रह्म उवाच चक्राम्बोजे समासीनं चक्राद्यायुधधारिणं चक्ररूपं महाविष्णुं चक्रमन्त्रेण चिन्तयेत्। सर्वावयवसम्पूर्णं भयस्यापि भयङ्करम् उग्रं त्रिनेत्रं केशाग्रिं ज्वालामालासमाकुलम् अप्रमेयमनिर्देश्यं ब्रह्माण्डव्याप्तविग्रहम् अष्टायुधपरिवारम् अष्टापदसमद्युतिम् अष्टारचक्रमत्युग्रं संवर्ताग्रिसमप्रभं दक्षिणैर्बाहुभिश्चक्रमुसलाङ्कशपत्रिणः ददानं वामतः शङ्खचापपाशगदाधरं रक्ताम्बरधरं देवं रक्तमाल्योपशोभितं रक्तचन्दनलिप्ताङ्गं रक्तवर्णामि वाम्बुदं श्रीवत्सकौस्तुभोरस्कं दीप्तकुण्डलधारिणं हारकेयूरकटकशृङ्गलाद्यैरलङ्कृतं दुष्टनिग्रहकर्तारं शिष्टानुग्रहकारिणम् एवं सौदर्शनं नित्यं पुरुषं यदि भावयेत् सौलभ्यचूडामण्याख्यं मया भक्त्या समीरितं चूडायुक्तं त्रिसन्ध्यायां यः पठेत् स्तोतुमुत्तमं भयं च न भवेत् तस्य दुरितं च कदाचन जले वापि स्थले वापि चोरदुःखमहापति सङ्ग्रामे राजसम्मर्दे शत्रुभिः परिपीडिते बन्धने निगले वापि सङ्कटेऽपि महाभये यः पठेत् परया भक्त्या स्तोत्रमेतज्जितेन्द्रियः सर्वत्र च सुखी भूत्वा सर्वान् कामान् आप्नुयात् इति श्रीसौलभ्यचूडामणिस्तोत्रम्।